पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मङ्गा, पद्मनाभप्रिया अलमेल् मङ्गा, पद्मोद्भवा पाहि अलमेल् मङ्गा, पद्मालया पाहि अलमेल् मङ्गा। अलमेल् मङ्गा अलमेल् मङ्गा पाहि हरिप्रिये अलमेल् मङ्गा। अलमेल् मङ्गा अलमेल् मङ्गा पाहि मां पाहि अलमेल् मङ्गा। सुप्रसन्ना पाहि अलमेल् मङ्गा, समुद्रतनया पाहि अलमेल् मङ्गा, सुरपूजिता पाहि अलमेल् मङ्गा, सरोजहस्ता देवी अलमेल् मङ्गा। अलमेल् मङ्गा अलमेल् मङ्गा पाहि हरिप्रिये अलमेल् मङ्गा। अलमेल् मङ्गा अलमेल् मङ्गा पाहि मां पाहि अलमेल् मङ्गा। सौभाग्यदायिनी अलमेल् मङ्गा, सरसिजनयना अलमेल् मङ्गा, सर्वज्ञशक्तिवे अलमेल् मङ्गा, सर्वं सहा पाहि अलमेल् मङ्गा। अलमेल् చెప్పండి. అస్మద్ గురుభ్యో నమః, అస్మత్ పరమ గురుభ్యో నమః, అస్మత్ పరమేష్ఠ గురుభ్యో నమః, అస్మత్ సర్వగురుభ్యో నమః, శ్రీమతే రామానుజాయ నమః, శ్రీ పరాంకుశదాసాయ నమః, శ్రీమద్ వ్యామనుమనయే నమః, శ్రీ పుండరీకాక్షాయ నమః, శ్రీమన్నాథమునయే నమః, శ్రీమతే సఠగోపాయ నమః, శ్రీమతే విశ్వక్సనాయ నమః, శ్రియై నమః, శ్రీధరాయ నమః. ఓం నమో వెంకటేశాయ శ్రీశేష పక్షీశ్వర పద్మగర్భ శైనేశముఖ్యాన్ ప్రతిబోధయంతాం శ్రీపాంచరాత్ర ఆగమ శాస్త్రమాద్యం విష్ణుం సదాహం శరణం ప్రపద్యే. దర్భేష్వాజయనః దర్భాన్ ధారయమాణః పవిత్రః ప్రాణానాయమ్య. ఒక్కసారి ముక్కు మూసుకోండి. ఓం భోః ఓం భవః వకం సవః వం మహః వంచనః వంతవః ఓకం సత్యం ఓం తత్సవితుః వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ మా భోజ్యోతిరథామృతం బ్రహ్మ భూర్భవస్య వరోం. చెప్పండి. శ్రీ గోవింద గోవింద గోవిందాయ నమః. మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయపరార్ధే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోः దక్షిణదిగ్భాగే శ్రీరంగస్య ఉత్తరప్రదేశే కృష్ణా కావేరీ మధ్యదేశే ఆదివరాహక్షేత్రే తిరుసుకగ్రామే శ్రీ పద్మావతి నాయిక్యాः సన్నిధౌ భగవత్ భాగవత ఆచార్య సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారిక చాంద్రమాణేన ప్రభవాది సృష్టి సంవత్సరాణం మధ్యే శ్రీ విశ్వావసు। नाम संवत्सरे दक्षिणायने हेमन्त ऋतौ पुष्यमासे कृष्णपक्षे तदयायाम् आश्लेष नक्षत्र युक्त वासरः वासरस्तु जयवासरे शुभ नक्षत्र शुभयोग शुभकर्ण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां शुभतिथौ श्रीमान् గోత్రోద్భవస్య నామధేయస్య నక్షత్రోద్భవస్య. మీ గోత్రం పేరు నామధేయం నక్షత్రం చెప్పుకోండి ఒక్కసారి. చెప్పండి. మమ కుటుంబస్య క్షేమః స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం మమ గృహే సర్వమంగళ కార్యాణి అనుకూల సిద్ధ్యర్థం మమ గృహే సకల శోక శత్రు నివారణ సిద్ధ్యర్థం మమ గృహే సకల భూత ప్రేత పిశాచి బాధ నివృత్తి సిద్ధ్యర్థం మమ గృహే సకల విషహరణ నివారణ సిద్ధ్యర్థం మమ గృహే సకల సంపత్కర సిద్ధ్యర్థం మమ గృహే సకల విద్యా ప్రాప్తి ద్వారా అఖండ ఐశ్వర్య స్థిరనివాస సిద్ధ్యర్థం శ్రీ పద్మావతి నాయిక్యాः సన్నిధౌ ప్రాతఃకాల శ్రీపాంచరాత్ర ఆగమోక్త ప్రకారేణ విష్ణు పద్మ కపింజల సంహితోక్త ప్రకారేణ ప్రాతఃకాల ఆరాధన అనంతరం శ్రీ పద్మావతి నాయక్యాः కళ్యాణ మహోత్సవం ఆచార్య ముఖేన కరిష్యే. ప్రథమతః నిర్విఘ్న పరిసమాప్తి అవాప్తి సిద్ధ్యర్థం శ్రీ విశ్వక్సేన ఆరాధనం కరిష్యే. తతః స్థలశుద్ధ్యర్థం దేహశుద్ధ్యర్థం ఆత్మశుద్ధ్యర్థం ద్రవ్యశుద్ధ్యర్థం మానసిక శుద్ధ్యర్థం శుద్ధ్యర్థం శుద్ధే పుణ్యాః వచనం కరిష్యే. తదంగత్వేన కన్యాదాన మహోత్సవం ఆచార్య ముఖేన కరిష్యే ఇతి సంకల్ప్య అమ్మవారిని ప్రార్థన చేసుకోండి. శ్రీ గురుభ్యో నమః. శ్రీ శ్రీవత్సాంకితం హృది భావయామి. भक्तजनों, भागवत प्रियों, दर्शकों एवं श्रोताओं, आज के इस पुण्य पावन अवसर पर चतुर्थी तिथि आश्लेषा नक्षत्र से युक्त इस पुण्य पावन अवसर पर भगवती पद्मावती देवी तथा भगवान वेंकटेश्वर स्वामी के दिव्य कल्याण महोत्सव का तिरुचानूरू जो सुखपुरी है वहाँ पर यह आयोजन कराया जा रहा है। विशेष रूप से जो विशेषतः ये जो आदिवराह क्षेत्र है, जो शेषाचल के दिव्य गिरियां हैं, इन गिरियों में स्थित श्री गुरुतुल्य क्षेत्र त्रिचानूरू में प्रतिनित्य कैंकर्य भगवान को समर्पित किया जाता है। यह हमारा सौभाग्य है कि भगवान के इस दिव्य कैंकर्य का हम साक्षी बनने जा रहे हैं। भक्तजनों, भगवान जो वैकुंठवासी नारायण हैं, जो अनंतशायी हैं, जो शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। जो भगवान समस्त लोकों के स्वामी हैं, सदा सर्वदा जो वैकुंठ में वास रहते हैं, वैसे दिव्य प्रभु नारायण यहाँ इस दिव्य क्षेत्र में श्री वेंकटेश्वर स्वामी के रूप में विराज रहे हैं। उनके दिव्य मंगल स्वरूप का यहाँ पर हमें दर्शन मिलता है। इस दिव्य क्षेत्र में भगवान कलयुग के नायक कलौ वेंकटनायक जैसे कहा जाता है, वैसे इस क्षेत्र में विशेष रूप से भगवान उस दिव्य मंगल स्वरूप में विराजते हुए हमें दर्शन देते हैं, जो शालिग्राम रूप में अति सुंदरतः, जो विशेषतः शंख चक्र वरद एवं कटिमुद्राओं के साथ अनेकों आभूषणों को धारण किए हुए माता महालक्ष्मी को अपने वक्षस्थल में व्यूह लक्ष्मी का स्थान देते हुए जो विराजते हैं, उन भगवान को श्रीनिवास के रूप में हम जानते हैं। उनका आज हम यहाँ पर दर्शन कर रहे हैं। उनकी अर्धांगिनी जो कलयुग के नायक श्री वेंकटेश्वर स्वामी हैं, उनका जो अवतार का जो मूलभूत कारण है वह भगवती श्री पद्मावती ही है, जो इस विशेष क्षेत्र में श्री तिरुचानूर क्षेत्र में जब भगवान वेंकटेश्वर स्वामी तप किए थे, उनके तप फल स्वरूप सूर्य नारायण भगवान द्वारा प्रसाद के रूप में, तप फल के रूप में माता पद्मावती देवी जो साक्षात लक्ष्मी स्वरूपिणी है, वह भगवती यहाँ इस क्षेत्र में तिरुचानूर में पद्म सरोवर में आविर्भाव हुई थी। वहां से आकाश राज की कन्या बनकर नारायणवन क्षेत्र में पली बड़ी तथा विवाह संपन्न अनंतर भगवती यहाँ आकर स्थिर रहने लगी। भक्तजनों, भगवान वेंकटेश्वर स्वामी जैसे कहते हैं, तिरुमला जैसा क्षेत्र अन्य न कभी था न होने वाला है, वैसे ही भगवान नारायण के इस दिव्य स्वरूप जैसा स्वरूप न कभी था न होने वाला है। वैसे दिव्य स्वरूप का हमें यहाँ पर दर्शन मिल रहा है। जो परंज्योति परमात्मा है, उनके दिव्य स्वरूप का यहाँ पर हमें दर्शन मिलता है। आचार्यगण प्रतिनित्य यह कैंकर्य नित्य कल्याण चक्रवर्ती को समर्पित करते हैं, जहाँ पर इनको नित्य कल्याणोत्सव कराया जाता है, अर्थात प्रतिनित्य इनका कल्याणोत्सव कराया जाता है, जिसके फलस्वरूप जो भी भक्तगण, दर्शक एवं श्रद्धालु इनके दर्शन का सौभाग्य पाते हैं, उनको समस्त सुखों की लाभ होती है तथा समस्त सृष्टि की सन्मंगलता बनी रहे। इस विशेष कारण को उद्देशित करते हुए यहाँ पर यह कैंकर्य भगवान को समर्पित किया जाता है। विशेषतः विश्वक्सेन आराधना से आरंभ करते हुए, कलश स्थापना कर, पुण्याह वचनादि कार्यक्रम करते हुए, यहाँ पर भगवान श्री वरुण का आवाहन करते हुए, पुण्याहम दीर्घमायुरस्तु के दिव्य संकल्पों के साथ समस्त सृष्टि को पावन करते हुए उस जल को अभिमंत्रित करेंगे तथा इस कैंकर्य में विशेष रूप से उस कलश जल का प्रयोग किया जाएगा जो अभिमंत्रित जल है। तत्पश्चात भगवान वेंकटेश्वर स्वामी तथा पद्मावती देवी के विशेष कैंकर्य रूप रक्षा सूत्रों का पूजन किया जाएगा, जहां पर भगवान के अति प्रिय भक्त एवं उनके अनन्य सेवार्थी भगवान अनंत का, शेषनाग का आवाहन करते हुए उन रक्षा सूत्रों में उनका पूजन किया जाएगा तथा प्रणवादि देवताओं का आवाहन करते हुए, दिव्य गायत्री मंत्रों का उच्चारण करते हुए विशेष रूप से उस ब्रह्मसूत्र में, यज्ञोपवीत में पूजन आदि क्रियाएं करेंगे। तत्पश्चात विशेष रूप से भगवान को वह रक्षा सूत्र, यज्ञोपवीत समर्पित करते हुए प्रथमावलोकन का विशेष कैंकर्य कराया जाएगा, जहां पर माता एवं प्रभु प्रथम बार इस विवाह उत्सव के माध्यम से एक दूसरे का दर्शन करेंगे। इस विशेष उत्सव को उनके विवाह महोत्सव में करवाया गया था, उसी का अनुसरण करते हुए आचार्यगण आज भी यह कैंकर्य भगवान को समर्पित करते हैं। यह कैंकर्य हम भक्तों को देखने के लिए प्राप्त हो, इसी कारणवश आगम विधानों का अनुसरण करते हुए यह कैंकर्य भगवान को समर्पित किया जाता है तथा कन्यादान आदि कार्यक्रमों के साथ विधि विधान पूर्वक यह कैंकर्य परिपूर्ण कराया जाता है, जहां पर भगवान नारायण जो स्वयं साक्षात सृष्टि के पालनहार हैं, अखिलांड कोटि ब्रह्मांड नायक हैं, वैसे दिव्य मूर्ति का वर के रूप में इस दिव्य सिंहासन पर आगमन के पश्चात उनके दिव्य चरणों का यहाँ पर अभिषेक किया जाएगा। विधि विधान पूर्वक क्रियमाण इस कैंकर्य का दर्शन करिए एवं समस्त सुखों की प्राप्ति पाइए। ओम नमो वेंकटेशाय। अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु प्रातः प्राणेन शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम्। बृहद्भिः सवितस्त्रिभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतगं रसम् सर्वगं सपूतमश्नाति सदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगं रसम् तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः संवृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रः नीते सह मा पुनातो सोमः स्वस्त्या वरुणः समेच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ ऋचं वाचं प्रपद्ये मनो यज प्रपद्ये साम प्राणं प्रपद्ये चक्षुश्रोत्रं प्रपद्ये भागोजसहोजो मयि प्राणापहनो यन्मे छिद्रं चक्षुषो हृदयस्य मनसो वाते तृण्णं बृहस्पतिर्मे तद्दधातु षण्णो भवतु भुवनस्य यस्पतिः। स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कयाः नश्चित्र आभो वधूते सदा वृदः सखा कया सचेष्टया वृता कस्त्वाः सत्यो मदानां मग्नहष्टो मत्सदन्दसः दृष्ट्वा च दारुजवसो अभेषो नः सखे नाम पिताजर्तॄणां शतं भवास्योतिभिः कया त्वन्न ओत्याभिप्रमन्दस वृषन् कया स्तोत्रभ्य आभरा इन्द्रो विश्वस्य राजते षण्णो अस्त्वद्विपदे षञ्चतुष्पदे षण्णो मित्रश्चं वरुणश्चन्नो भवत्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णोरुक्रमः षण्णो वातः पवताग्निः षण्णस्तपतु सूर्यः षण्णकणक्रदत्पर्जन्यो अभिवर्षतु अहानिशं भवन्तु न शग्नरात्र्यः प्रतिधीयताम् षण्ण इन्द्राग्ने भवतामवोभिः इन्द्र वरुणारातः षण्ण इन्द्राभूषणा वाजसातौ समेन्द्र सोमा सुभिताय संयोः। षण्णो देवीरविष्टय आपो भवन्तु पीतये संयोरभिस्रावन्तु नः शना पृथिविनो भवान् रक्षरनिवेशने यच्छानः शर्म सप्रथाः आपोहिष्ठामयो भुवस्तान ऊर्जदधातनः महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनाः उषतेरेव मातराः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वधा आपो जनयधा जनाः द्यौशान्तिरन्तरिक्षज्ञ शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः शान्तिरेव शान्तिः धृते दृग् मामित्रस्य मा चक्षुषा सर्वाणि भूतानि समेक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समेक्षे मित्रस्य चक्षुषा समेक्षामहे धृतदृग् यो संदृशे जेव्यासंयोक्ते संदृशे जेव्यासं नमस्ते हरसे शोचिषे नमस्ते अस्वर्चिषे अन्याग्रस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग् शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नास्तु यथा स्वः यतो यतः समेहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रिया न आप ओषधयः सन्तु दुर्मित्रिया तस्मै सन्तु योऽस्मान् वेष्ट्यं च वयं विष्मः तच्चक्षुर्देवहेदं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतज्ञ शृणुयाम शरदः शतम् यो शान्तिरन्तरिक्षज्ञ शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः शान्तिरेव शान्तिः देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्यां पूष्णाहस्ताभ्याम् आददे नारीरसे युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः होत्रा दधेवयुनां विदेकयन्महे देवस्य सवितुः परिष्टुतिः देवेद्या वा पृथिवे मखस्य वा मद्यशिरोराध्यासं देवयजन पृथिव्याः। मखाय त्वा मखस्य त्वा शीर्ष्णे देव्यो वम्रयो भूतस्य प्रथमजा मखस्य वोद्यशिरोराध्यास देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे इयत्यग्र आसेर्मखस्य तेद्यशिरो राध्यासं देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे इन्द्रस्यौजस्थमखस्य वोद्यशिरो राध्यासं देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे प्रैतो ब्रह्मणस्पतिः प्रदेव्येतु सोऽनृता अच्छा वीरन्नर्यं पङ्क्तिरादसं देवा यज्ञं नायन्तु नः मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे मखस्य शिरोऽसि मखाय त्वा मखस्य त्वा शीर्ष्णे मखस्य शिरोऽसि मखाय त्वा मखस्य त्वा शीर्ष्णे मखस्य शिरोऽसि मखाय त्वा मखस्य त्वा शीर्ष्णे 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 अश्वस्य त्वा वृष्णशक्नाधोपयामि देव यजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे अश्वस्य त्वा वृष्णशक्नाधोपयामि देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे अश्वस्य त्वा वृष्णशक्नाधोपयामि देवयजन पृथिव्याः मखाय त्वा मखस्य त्वा शीर्ष्णे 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 ऋजवे त्वा साधवे त्वा सुक्षित्यै त्वा मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे मखाय त्वा मखस्य त्वा शीर्ष्णे यमाय त्वा मखाय त्वा सूर्यस्य त्वा तपसे देवस्त्वा सविता मध्वानक्त्वा पृथिव्याः सज्ञस्पृशस्पाहि अर्चरसि शोचरसि तपसि अनाधृष्टा पुरस्तादग्नेराधिपत्य आयुर्मेधाः पुत्रवते दक्षिणत इन्द्रस्याधिपत्ये प्रजां मेदोः। सुषदा पश्चाद्देवस्य सवितुराधिपत्ये चक्षुर्मेधा आश्रोतिरुत्तरतो भातुराधिपत्ये रोयस्पोषं मेदोः धृतिरुपरिष्टात् बृहस्पति राधिपत्य ओजो मेधा विश्वाभ्यो मानाष्ट्राभ्यस्पाहि मनोरश्वासि। स्वाहा मरुद्भ्यः परिश्रीयस्व देवः सज्ञस्पृशस्पाहि। मधु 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 गर्भो देवानां पिता मातीनां पतिः प्रजानां सन्देवो देवेन सवित्रागतसज्ञ सूर्येण रोचते। समग्निरग्निना गत सन्दैवेन सवित्रा सज्ञ सूर्येण रोचिष्टा। स्वाहा समग्न्यस्तपसा गत सन्दैव्येन सवित्रा सज्ञ सूर्येण रोरुचत। भर्ता दिवो विभाति तपसस्पृथिव्यां भर्ता देवो देवानाममर्त्यस्तपोजाः। वाचमस्मै नियच्छद वायुवम् अपश्यङ्गोपामने पद्यमानमा च परा च पथिभिश्चरन्तम्। ससद्धे चेत् सविषो चेर्वसान आवरे वर्ति भुवनेष्वन्तः। विश्वासां भुवां पते विश्वस्य मनसस्पते विश्वस्य वचसस्पते सर्वस्य वचसस्पते। देवश्रुत्वं देवघर्म देवो देवान् पाह्यत्र प्रावीरणोवान् देववीतये। मधुमाधेभ्यां मधुमाधोचेभ्यां हृदय त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वो अध्वरं दिवि देवेषु धेहि। पिता नोऽसि पिता नो बोधि नमस्ते अस्तु मामाहिग्रसेः। त्वष्ट्रमन्तस्त्वा सपेम पुत्रान् पशोन्मये धेह्यरेष्ठाहग् सह पत्या भूयासम्। अह केतुना जुषताग् सुज्योतिर्ज्योतिषा स्वाहा। रात्र्यः केतुना जुषताग् सुज्योतिर्ज्योतिषा स्वाहा। ॐ इन्द्रम् इंदिरारमण गोविंदा गोविंदा। भक्तजनों, भगवान वेंकटेश्वर स्वामी के दिव्य कल्याण महोत्सव में यहाँ पर विधि विधान पूर्वक समस्त जो कैंकर्य है उनको समर्पित किए गए हैं तथा कन्यादान का सुमुहूर्त उनको कराया जा रहा है, जहाँ पर कन्याम कनक संपन्नाम कनकाभरणैर्युताम दास्यामि विष्णवे तुभ्यम ब्रह्मलोक जिगीर्षया, यह दिव्य संकल्प लेते हुए प्रथमावलोकन का यहाँ पर कैंकर्य कराया जा रहा है, जहाँ पर माता एवं प्रभु प्रथम बार एक दूसरे का दर्शन करेंगे तथा जो जीरा एवं गुड़ का मिश्रण है वह उनको सहस्रार जो चक्र होता है वहां पर वह रखा जाता है ताकि ब्रह्म का ज्ञान उनको मिल सके, ताकि वह परब्रह्म का वह जो रूप है वह वो पा सके। यह कैंकर्य कराने के पश्चात कन्यादान का मुहूर्त कराया जाएगा, जहाँ पर हमारी कन्या जो साक्षात लक्ष्मी स्वरूपिणी है, हे विष्णु स्वरूप भगवान आपको समर्पित करते हैं। यह कैंकर्य यह संकल्प लेते हुए कैंकर्य परिपूर्ण कराया जाता है। भक्तजनों, समस्त लोकों के नायक पालनहार प्रभु श्री वेंकटेश्वर स्वामी जो नमस्त्रैलोक्यनाथाय विश्वरूपाय साक्षिणे शिवब्रह्मादिवंद्याय श्रीनिवासाय ते नमः। जो भगवान तीनों लोकों के स्वामी हैं, विराट विश्वरूप हैं, वैसे दिव्य प्रभु इन्द्रम् अर्केभिः अर्किणः इन्द्रम् वाणीः अनूषत गायन्ति त्वा गायत्रिणः अर्चन्ति अर्कम् अर्किणः ब्रह्माणः त्वा शतक्रतविति शतक्रतो उदिति वगंशम् इव येमिरे अगंहो मुच इत्यगंहः मुचे प्रेति भरेम मनीषाम् ओशिष्ठदावुण्ण इत्योशिष्ठदावुण्णे सुमतिमिति सुमतिं गृणानाः इदम् इन्द्रप्रतीति हव्यं गृभाया सत्याः सन्तो यजमानस्य कामाः विवेशायत् मा आधिषणा अजजानास्तवै पुरा पार्यात् इन्द्रम् अह्नः अगंहसः यत्रापि परत् यथा आनः नावा इवायान्तम् उभये ए हवन्ते ए प्रेति सम्राजमिति सम्राजम् प्रथमम् अध्वराणा अगंहो मुचमित्यगंहः मुचम् वृषभम् यज्ञियानाम् अपाम् नपातम् अश्विना हयन्तम् अस्मिन् नरः इन्द्रियं धत्तम् ओजः। वीतिनः इन्द्रामृधः जहि नीचा यच्छा पृतन्यतः अधस्पदमित्यधः पदं तम् ईं कृधीयः अस्मान् अभिदासतीत्यभिदासति इन्द्र क्षत्रम् अभीति वामम् ओजः अजायथाः वृषभाचर्षणीनाम् अपेति अनुदः जनम् अमित्रयन्तमित्यमित्रायन्तम् उरुं देवेभ्यः अकुर्णोः उ लोकं मृगः न भीमः कुचरः गिरिष्ठा इति गिरिस्थाः परावत इति परावतः एति जगाम परस्याः सृकं सगंशायेति संशाय पविम् इन्द्रातिग्मम् वीति शत्रून् ताढि वीति मृधः नुदस्व वीति शत्रून् वीति मृधः नुद वीति वृत्रस्य हनु इति रुज वीति मन्युम् इन्द्रभामितः अमित्रस्य अभिदासत इत्यभिदासतः त्रातारम् इन्द्रम् अवितारम् इन्द्रम् हवे हव इति हवे ए हवे सुहवमिति सुहवम् शूरम् इन्द्रम् हुवे नो शक्रम् पुरुहूतमिति पुरुहूतम् इन्द्रम् स्वस्ति नः मघवेति मघवा आधातु इन्द्रः मा ते अस्याम् सहसावन्निति सहसा वन्ने परिष्टौ अघाय भूमा हरिव इति हरिवः परादा इति परादैत्रायस्वानः अवृकेभिः वरूथैः तव प्रियासः सूरिषु श्यामा अनवः ते रथम् अश्वाया तक्षन् त्वष्टा वज्रम् पुरुहूतेति पुरुहूताद्युमन्तमिति द्युमन्तम् ब्रह्माणः इन्द्रम् महयन्तः अर्कैः अवर्धयन् अहये हन्त वै ओ वृष्णे यत् ते वृषणः अर्कम् अर्चान् इन्द्र ग्रावाणः अदितिः सजोषा इति सा जोषा आह अनश्वासः ये पवयः रथाः इन्द्रेषिता इतीन्द्र इषिताः अभ्यवर्तन्तेत्यभि अवर्तन्तादस्यून् ॐ पाकयज्ञमिति पाकयज्ञं वै अन्विति आहिताग्नेरित्याहिता अग्नेः पशवः उपेति तिष्ठन्ते इडा खलु वै पाकयज्ञ इति पाकयज्ञः सा एषा अन्तरा प्रयाजानु याजानिति प्रयाजा अनुयाजान् यजमानस्य। लोके अवहितेत्यवहिता आताम् आह्रियमाणामित्या आह्रियमाणाम् अभि आह्रियमाणायामित्या आह्रियमाणायाम् अभीति मन्त्रयेत। स्वरूपवर्षवर्ण इति स्वरूप वर्षवर्णे एति हि इति पशवः वै इडा पशून् एव उपेति ह्वयते यज्ञं वै देवाः अदुह्रन् यज्ञः असुरान् अदुहत् ते असुराः यज्ञदुग्धा इति यज्ञादुग्धाः परेति अभवन् यः वै यज्ञस्य दोहं विद्वान् यजते अपीति अन्यं यजमानं दुहे एषा मे सत्या आशीरित्या आशीः अस्या यज्ञस्य भूयात् इति आह। एषः वै यज्ञस्य दोहः तेन एव एनं दुहे प्रत्ता वै गौः दुहे प्रत्ता इडा यजमानाय दुहे एते वै इडायै स्तना आह इडा उपहूतेत्युपहूता इति वायुः वत्सः यरिः होता इडा अम् उपह्वयेतेत्युपह्वयेत तरिः यजमानः होतारम् ईक्षमाणः वायुं मनसा ध्यायेत्। मात्रे वत्सम् उपावसृजतीत्युप अवसृजति सर्पेण वै यज्ञेन देवाः सुवर्गमिति सुवहागं लोकम् आयन् पाकयज्ञेनेति पाकयज्ञेन मनुः अश्राम्यत् सा इडा मनुम् उपावर्ततेत्युपा आवर्तता ताम् देवासुरा इति देवा असुराः वीति अह्वयन्त प्रतीचीं देवाः पराचीम् असुराः सा देवान् उपावर्ततेत्युपा आवर्तत पशवः वै तत् देवान् अवृणत पशवः असुरान् अजहुः यं कामयेत अपशुः स्यात् इति पराचीम् तस्या इडाम् उपेति ह्वयेत अपशुः एव भवति यं कामयेत पशुमानिति पशुमान् स्यात् इति प्रतीचीम् तस्या इडाम् उपेति ह्वयेत पशुमानिति पशुमान् एव भवति। ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः तु वै इडाम् उपेति ह्वयेत यः इडाम् उपहूयेत्युपाहूय आत्मानम् इडायाम् उपह्वयेतेत्युपह्वयेत इति सा नः प्रिया सुप्रतूर्तिरिति सुप्रतूर्तिः मघोनी इति आह इडाम् एव उपहूयेत्युपाहूय आत्मानम् इडायाम् उपह्वयेतेत्युपह्वयेत इति सा नः प्रिया सुप्रतूर्तिरिति सुप्रतूर्तिः मघोनी इति आह। इडायाम् उपेति ह्वयते एव्यस्तमिति वि अस्तम् इव वै एतत् यज्ञस्य यत् इडा आसामि प्राश्यन्तीति प्राश्यन्ति सामि मार्जयन्ते एतत् प्रतीति वै असुराणां यज्ञः वीति अच्छिद्यत ब्रह्मणा देवाः समिति अदधुः बृहस्पतिः तनुता अम् इमं नः इति आह। ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव यज्ञं समिति दधाति विच्छिन्नमिति विच्छिन्नं यज्ञं समिति इमं दधातु इति आह। सन्तत्या इति सन्तत्यै विश्वे देवाः इह मादयन्ताम् इति आह। सन्तत्येति सन्तत्या एव यज्ञं देवेभ्यः अन्विति दिशति यां वै। पद्मावती पाहि अलरमेल मंगा। भक्तजनों, भगवान वेंकटेश्वर स्वामी के इस दिव्य कल्याण महोत्सव में समर्पित करने वाले विशेष मंगल सूत्रों का हमें दर्शन मिल रहा है, जो भगवान के हाथों से माता श्री महालक्ष्मी स्वरूपिणी पद्मावती देवी को जो समर्पित किए जाएंगे, वैसे दिव्य मंगल सूत्र का हमें दर्शन मिल रहा है। अभिषेक आदि कैंकर्यों के साथ विशेष अलंकरण आदि विधियां समर्पित करते हुए सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबिके देवी नारायणी नमोस्तुते। जो वह सर्वमंगला स्वरूपिणी भगवती हैं, वो भगवती को आवाहन करते हुए विशेष रूप से उन मंगल सूत्रों में पूजन आदि क्रियाएं करते हुए। भगवान के हाथों माता को समर्पित करेंगे। वह भगवान जो मंगलम भगवान विष्णु, मंगलम गरुड़ध्वज, मंगलम पुंडरीकाक्षा, मंगलायतनो हरि, जो भगवान समस्त मंगलत्व का जो रूप है, समस्त सृष्टि का जो रूप है, वैसे दिव्य भगवान के हाथों से माता को वह मंगलसूत्र पहनाने जा रहे हैं। आचार्यगण यहाँ पर इस दिव्य कैंकर्य को परिपूर्ण करते हुए यहाँ पर धूप दीप नैवेद्य आदि विधियों के साथ विशेष रूप से यहाँ पर तांबूलादि विशेष यहाँ पर समर्पित करते हुए भगवान को यहाँ पर आरती करेंगे। भक्तजनों, भगवान जो नारायण है, जो विना वेंकटेशम ननाथो ननाथ सदा वेंकटेशम स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ, जो भगवान वेंकटेश्वर स्वामी हैं, उनको जो भक्तगण उनको समर्पित करते हुए जो उनको मानते हैं, जो भगवान के प्रति भक्ति रखते हैं, उन भक्तों के लिए भगवान बारंबार अवतार लेते हैं और उन भक्तों पर कृपा बरसाने हेतु स्वयं साक्षात चलकर आते हैं। इस दिव्य मंगल कल्याण उत्सव के माध्यम से उनके भक्तों पर कृपा बरसाने हेतु, हम भक्तों पर कृपा बरसाने हेतु यहाँ पर विराज रहे हैं। दर्शन करिए इन दिव्य मंगल स्वरूप का इस महान उत्सव। ज्योतिष्पागस्तेजस्वानातपग्रस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో, సూసకాల పేరంటాండ్లు శోభాన పాడరో, మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు. यज्ञम् एव तत् महयति अथो इति देवत्रेति देवत्र एव दत्तं कुरुते आत्मन् पशून् रमयते ददतः मे एमाक्षायि इति आह अक्षितिम् एव उपेति एति कुर्वतः मे एमा उपेति दधत् इति आह भूमानम् एव उपेति एति सग्श्रव इति संश्रवाः सौवर्चनसः तुमिञ्जम् औपोदितिमित्यौप उदितिम् उवाच यत् सत्रिणा अं होता अभूः काम् इडा अम् उपेति अह्वथाः इति ताम् उपेति अह्वे इति ह उवाच या प्राणेनेति प्राणेन देवान् दाधार व्यानेनेति वि अनेन मनुष्यान् अपानेनेत्यप अनेन पितॄन् इति छिनत्ति सा न छिनत्ति इति छिनत्ति इति ह उवाच शरीरं वै अस्यै तत् उपेति अह्वथाः इति ह उवाच गौः वै अस्यै शरीरं गां वा वातौ तत् परीति अवदतां या यज्ञे दीयते सा प्राणेनेति प्राणेन देवान् दाधार यया मनुष्याः जीवन्ति सा व्यानेनेति वि अनेन मनुष्यान् यां पितृभ्य इति पितृभ्यः घ्नन्ति सा अपानेनेत्यप अनेन पितॄन् यः एवं वेद पशुमानिति पशुमान् भवति अथ वै ताम् उपेति अह्वे इति ह उवाच या प्रजा इति प्राजाः प्रभवन्तीरिति प्रभवन्तीः प्रतीति आभवतीत्या आभवति इति अन्नं वै अस्यै तत् उपेति अह्वथाः इति ह उवाच ओषधयः वै अस्याः अन्नम् ओषधयः वै प्रजा इति प्राजाः प्रभवन्तीरिति प्रभवन्तीः प्रति एति भवन्ति यः एवं वेद अन्नाद इत्यन्न अदः भवति अथ वै ताम् उपेति अह्वे इति ह उवाच या प्रजा इति प्राजाः पराभवन्तीरिति परा भवन्तीः अनुगृह्णातीत्यनुगृह्णाति प्रतीति आभवन्तीरित्या भवन्तीः गृह्णाति इति प्रतिष्ठामिति प्रतिस्थां वै अस्यै एतत् उपेति अह्वथाः इति ह उवाच इयम्। सप्तजिह्वाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधा राजयन्ति सप्तयोनीरापृणस्वा घृतेन स्वाहा। त्रेधा निदधे पदं समूढमस्य पागं सुरे। सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ये च विद्महे विष्णुपत्न्यै धीमहि ಅಲಮೇಲು ಮಂಗವು ನಿನ್ನಾತಡೆ ನಿಯರಗಡ ಅಲಮೇಲು ಮಂಗವು ನಿನ್ನಾತಡೆ ನಿಯರಗಡ ಎಲಮಿನಿಯಡ ಕಾತಡು ಇಚ್ಚಕುಡೆ ಕದವೇ ಅಲಮೇಲು ಮಂಗವು ನಿನ್ನಾತಡೆ ನಿಯರಗಡ ಎಲಮಿನಿಯಡ ಕಾತಡು ಇಚ್ಚಕುಡೆ ಕದವೇ. తప్పక చూచినవాడు తగులకేలమానినే కప్పురమిచ్చినవాడు కైకొనడటే. తప్పక చూచినవాడు తగులకేలమానినే. न नाथो न नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।